नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। रेल यात्रिकाणां दीर्घकाल निवेदनपश्चात्तले कण्णूर बेङ्गलूर यशवन्तपुर एक्स्प्रेस् रेल यानस्य यात्रा कोळिकोड रेल निस्थानं यावत् दीर्घीकृत्य रेल्वे संघः बेङ्गलूर रेल निस्थानात् प्रस्थास्यमानं यानं कण्णूर देशमागत्य पुनः पञ्चकल ऊन 11 तलश्शेरी वडगर कोयिलाण्डी रेल निस्थानेषु स्थगित्वा कोळिकोड रेल निस्थानं प्रति गच्छति। सायङ्काले 3:30 प्रस्थास्यमानं यानं 5 होरासमये कण्णूर देशमागत्य पुनः बेङ्गलूर रेल निस्थानं प्रति गमिष्यति। उत्तरप्रदेश राज्ये राजधान्यां लक्नो देशे प्रशान्तगिरि पंडित इति देवालयपुरोहितम् आक्रम्य जनसञ्चयः। मांसाहारं भक्ष्यमानस्य पुरोहितस्य प्रशान्तगिरि महोदयस्य चित्राणि सामूहिकमाध्यमद्वारा प्रचलितस्य पश्चात्तले एव प्रकोपिताः जनसञ्चयः तम् आक्रमति स्म। मुख्य पुरोहितः अस्य पिता संतोष गिरि महोदयः मांसाहारम् अभुञ्जत् इति हेतोः स्वपुत्रं विरुद्ध्य मन्दिरात् निष्कासितः इति प्रस्तावनां च अकरोत्। GCC राष्ट्रेषु भक्ष्यसुरक्षां निर्णीय लुलु संघस्य चार्टर्ड वस्तुवाहन विमानाः प्रस्थितवन्तः। अतीतदिने कोच्चि अन्ताराष्ट्र विमानपत्तनात् कुवैत् एर्वेस् वस्तुवाहनविमानः 36 टन् फलशाकानि आदाय कुवैत् देशं प्रति यात्राम् अकरोत्। अतीतदिने च एतिहाद् विमानसङ्घस्य प्रत्येक विशेषवस्तुवाहकविमानः 80 टन् भक्ष्योत्पन्नानि आवहन्तः अबुधाबी देशं प्रति प्रस्थितवान् च। GCC राष्ट्रेषु विद्यमानासु लुलु हैपर् मार्केट् शृङ्खलासु भक्ष्यसुरक्षा निर्णयं कर्तुं लुलु संघः प्रतिज्ञाबद्धः भवतीति लुलु संघनेता श्री यूसुफ् अली प्रख्यापयति स्म। धन्यवादः।